इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना कथितं यत् केनापि देशेन स्वार्थपूर्त्यर्थं खनिजानां प्रौद्योगिकीनाम् आपूर्ति श्रृंखलानां च शस्त्ररूपेण प्रयोगः न कर्तव्यः। सहैव तेन ब्रिक्स देशेभ्यः कृत्रिमबुद्धिमत्तायाः उत्तरदायित्वपूर्ण प्रयोगाय आह्वानं कृतम्। प्रधानमन्त्रिणा संयुक्तराष्ट्र सुरक्षा परिषदा विश्वबैंकेन अन्ताराष्ट्रिय मुद्राकोषेण विश्वव्यापारसंघटनेन च समाह्वानानि प्रतिबिम्बयितुं त्वरया परिष्कारार्थम् आह्वानं कृतम्। रक्षामन्त्रिणा राजनाथसिंहेन प्रोक्तं यत् सिन्दूराभियानावधौ भारतीय उपकरणानां सामर्थ्येन स्वदेशी रक्षोत्पादानां वैश्विकस्तरे आवश्यकता संवर्धिता। ऋतुविभागेन ओडिशा, छत्तीसगढ़, पूर्वी मध्यप्रदेशेषु अतिवृष्टेः रेड अलर्ट इति सञ्चेतना सहैव उत्तराखण्डाय ऑरेंज अलर्ट इति सञ्चेतना प्रसारिता। अपि च विम्बल्डन टेनिस प्रतिस्पर्धायां युकी भाम्बरी सहैव तस्य अमेरिकी सहभागी रॉबर्ट गैलेवो इत्येतौ अद्य सायं लंदन नगरे पुरुषयुगलक्रीडायाः तृतीय चक्रे क्रीडिष्यतः। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्रिणा नरेन्द्रमोदिना कथितं यत् केनापि देशेन स्वार्थपूर्त्यर्थं खनिजानां प्रौद्योगिकीनाम् आपूर्ति श्रृंखलानां च शस्त्ररूपेण प्रयोगः न कर्तव्यः। तेनोदीरितं यत् महत्वपूर्ण खनिजेषु प्रौद्योगिकीषु च सहयोगेन सह आपूर्ति श्रृंखलानां सुरक्षार्थमपि अवधानं भवेत्। श्रीमोदिना प्रोक्तं यत् याचनाधारितनिर्णये दीर्घकालिक वित्तीय स्थैर्ये सहैव डेवलपमेंट बैंक परियोजनासु स्वस्थ सामर्थ्याङ्कस्य च रक्षणे ध्यानं केन्द्रितं स्यात्। प्रधानमन्त्रिणा प्रोक्तं यत् 21तमे शतके जनानां प्रगतिः कल्याणं च प्रौद्योगिक्यां विशेषतः कृत्रिम बुद्धिमत्तायां च आश्रितमस्ति। प्रधानमन्त्रिणा ब्रिक्स देशेभ्यः कृत्रिम बुद्धिमत्तायाः उत्तरदायित्वपूर्ण प्रयोगाय आह्वानं कृतम्। भारतेन प्रोक्तं यत् ब्रिक्स नेतॄणां घोषणापत्रे वैश्विक दक्षिणस्य अधिकांशचिन्ताः समावेशिताः सन्ति। रियो डी जेनेरियो इत्यत्र ब्रिक्स शिखर सम्मेलनस्य प्रथमदिनस्य समापनानन्तरं वार्ताहरान् सम्बोधयन् विदेश मन्त्रालयेन आर्थिक सम्बन्ध सचिवेन दम्मू रवि इत्यमुना प्रोक्तं यत् प्रधानमन्त्रिणा मोदिना बहुपक्षीय वैश्विक संघटनेषु परिष्कारस्य आवश्यकता दृढतया प्रकाशिता। He reiterated that the global organizations of the 20th century lacked the capacity to deal with the challenges of the 21st century, and therefore he underscored the importance of reforming the multilateral organization. He called for a multipolar and inclusive world order and stated that the global governance institution must undergo urgent reform to reflect the contemporary realities and times. एकस्मिन् सत्रे हस्तक्षेपावधौ प्रधानमन्त्रिणा प्रोदीरितं यत् संयुक्त राष्ट्र सुरक्षा परिषदा विश्वबैंकेन अन्ताराष्ट्रिय मुद्राकोषेण विश्वव्यापार संघटनेन च समाह्वानानि प्रतिबिम्बयितुं त्वरया परिष्कारः कर्तव्यः। दम्मू रवि इत्यनेन एतदपि प्रोक्तं यत् पहलगाम आतङ्क्याक्रमणस्य समेभ्यः देशेभ्यः सर्वसम्मत्या कठोर शब्देषु निन्दापि शिखर सम्मेलनस्य मुख्याकर्षणम् आसीत्। Honorable Prime Minister's visit assumes added importance, and the fact that India is a founding member of the BRICS, India had always participated in the BRICS summit, and also the fact that next year India will be taking over the chair. Honorable Prime Minister's participation assumes greater significance and importance given that background. रक्षामन्त्रिणा राजनाथसिंहेन प्रोक्तं यत् सिन्दूराभियानावधौ प्रदर्शित भारतीय उपकरणानां सामर्थ्येन स्वदेशी रक्षोत्पादानां वैश्विकस्तरे आवश्यकता संवर्धिता। अद्य नवदिल्ल्यां नियन्त्रकानां सम्मेलने प्रवदता रक्षामन्त्रिणा एतत् प्रकाशितं यत् भारतस्य रक्षोद्योगेषु अपार सम्भावनाः निहिताः। तेनोदीरितं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भारतेन रक्षाक्षेत्रे प्रायः आत्मनिर्भरता स्वायत्तीकृता। तेन कथितं यत् विदेशेभ्यः आयात्यमानानि अधिकांश रक्षोपकरणानि इदानीं देशे एव निर्मीयन्ते।
हमारा डिफेंस एक्सपेंडिचर कुछ ऐसा होना चाहिए जिसमें सिर्फ हमारा बजट न बढ़े बल्कि उस बजट का राइट डिप्लॉयमेंट एट द राइट टाइम फॉर द राइट ऑब्जेक्टिव भी उतना ही जरूरी हो। आज हमारे डिफेंस सेक्टर की ओर पूरी दुनिया की निगाहें हैं। ऑपरेशन सिंदूर के दौरान जो हमने शौर्य दिखाया है हमारे सेना के जवानों ने, उसके बाद हमारे इंडिजिनस प्रोडक्ट्स की ग्लोबल डिमांड और बढ़ रही है। रक्षामन्त्रिणा रक्षार्थशास्त्रोपरि बलं प्रदत्तं यत्र पुनः शस्त्रीकरणसम्बद्धनिवेशः सजवं प्रवर्तमानः वर्तते। श्रीसिंहेन कथितं यत् अद्य अमेरिका यूरोपीयदेशान् समेत्य सर्वेऽपि प्रमुखदेशाः रक्षाव्यये सजवगत्या समेधमानाः सन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। सर्वोच्च न्यायालयेन अद्य बिहारराज्ये मतदातासूचीनां विशेष गहन पुनरीक्षणस्य सन्दर्भे निर्वाचनायोगस्य निर्णयस्य विरोधे प्राप्त याचिकानां विचार विमर्शाय स्वीकृतिः प्रदत्ता। एतासां याचिकानां वादश्रवणं गुरुवासरे भविष्यति। न्यायमूर्तिः सुधांशु धूलिया सहैव न्यायमूर्तिः जयमाल्या बागची इत्यनयोः पीठेन वादश्रवणाय सहमतिः प्रकटिता। राज्ये विशेष गहन पुनरीक्षणस्य प्रकारः सहैव समयश्च इत्येतयोः सन्दर्भे निर्वाचनायोगस्य पदक्षेपमाश्रित्य सर्वोच्च न्यायालये विवादः समंकितः। भारतस्य उपराष्ट्रपतिना श्रीजगदीप धनखड़ेन लोकतन्त्रस्य त्रयाणां स्तम्भानां न्यायपालिका, विधायिका, कार्यपालिका इत्येतेषां मध्ये साम्यस्थापनाय बलं प्रदत्तम्। सः अवदत् यत् प्रत्येक संस्था स्वकीये क्षेत्रे सर्वोच्चं वर्तते, किन्तु यदा एका संस्था अन्यस्य क्षेत्रे अवैधं प्रवेशं करोति तदा सः लोकतन्त्राय सम्भावितसङ्कटं जनयितुं शक्नोति। अद्य केरलस्य कोच्चिनगरे नेशनल यूनिवर्सिटी ऑफ एडवांस लीगल स्टडीज इत्यत्र छात्रैः सह संवादे उपराष्ट्रपतिना एतदुक्तम्। रेलमन्त्रिणा अश्विनी वैष्णवेन अद्य उद्घोषितं यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे रेलवे राष्ट्रविकासाय प्रतिबद्धो वर्तते। बिहारराज्यस्य समस्तीपुरनगरस्य कर्पूरी ग्राम रेलस्थानके एकस्यां सभायां श्रीवैष्णवः अवदत् यत् गतैकादश वर्षेषु 33,000 किलोमीटर मितादपि अधिकाः नवीन रेलमार्गाः विस्तारिताः। तथैव तेन सबलं प्रोक्तं यत् एनडीए शासनकाले रेलवे व्यवस्थायाम् उत्कृष्ट क्रान्तिः दृश्यते। सहैव अतीव आधुनिक रेलयानानि नूतन प्रविधयश्चापि उपलभ्यमानानि सन्ति। मध्य महाराष्ट्रे विदर्भे च तीव्रादपि अतितीव्रतर वृष्टेः अनुमानं प्रकटीकृतम्। ऋतुविभागेन अद्य गुजरात, राजस्थान, हरियाणा, कोंकण, गोवा, ओडिशा, तटीय कर्णाटक, उत्तरप्रदेशान् समेत्य उत्तरपश्चिम भारतस्य कतिचित् भागेषु गर्जनस्य, तीव्रवातस्य, विद्युद्योतनेन सह अतितीव्र वृष्टेः भविष्यवाणी कृता। आकाशवाण्या सह संवादक्रमे IMD इत्यस्य वरिष्ठवैज्ञानिकेन RK जेनामणि इत्यमुना कथितं यत् ओडिशा, छत्तीसगढ़, पूर्वी मध्यप्रदेशेभ्यश्च अतिवृष्टेः रेड अलर्ट इति सञ्चेतना प्रसारिता। अपरत्र उत्तराखण्डाय अद्य ऑरेंज अलर्ट इति सञ्चेतनापि प्रसारिता वर्तते। तेनोदीरितं यत् दिल्ली NCR इत्यत्र आगामिषु 2 दिवसेषु अल्पात् मध्यमवृष्टेः सम्भावना अपि वर्तते। विम्बल्डन् टेनिस प्रतिस्पर्धायां यूकी भाम्बरी सहैव तस्य अमेरिकी सहभागी रॉबर्ट गैलेवो इत्येतौ अद्य सायं लंदन नगरे पुरुषयुगलक्रीडायाः तृतीयचक्रे क्रीडिष्यतः इति वार्ताः।